वैश्विक अष्टादश श्लोकी गीता पाठे भवतीनां च हार्दिकं स्वागतम्। सावधान। ज्ञान मुद्रा स्थिति। ब्रह्मनाद। ओम अथ वैदिक मंगलाचरणम्। ओम यज्जागृतो धूरमुदयति दैवं तदु सुप्तसरितैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु तन्मे मनः शिव संकल्पमस्तु तन्मे मनः शिव संकल्पमस्तु। ओम श्री परमात्मने नमः। अथ अष्टादश श्लोकी गीता पाठ। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे मामकाः पाण्डवाश्चैव किम कुर्वत् संजय। श्री भगवानुवाच कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त्व कर्मणि कर्मणैव हि संसिद्धिः आस्थिता जनकादयः लोकसंग्रम एवापि सम्पश्यन् कर्तुमर्हसि। एवं ज्ञात्वा कृतं कर्म कुरु कर्मैव तस्मात् त्वं पूर्वहि पूर्वतरं कृतं ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इवाम्भसा आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन। सुखं वा यदि वा दुःखं स योगी परमो मतः मत्तः परतरं नान्यः किञ्चित् अस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मनोबुद्धि मामे वैशस्य संशयः मया धक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमः प्रजः। संजय उवाच दिवि सूर्यसहस्रस्य भवेद्युगपद् उत्थिता यदि भासदृशी साक्षात् भासस्तस्य महात्मनः संनियमेन्द्रियग्रामं सर्वत्र
सह फलम् शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानिवासयात् दैवी सम्पत्तिमोक्षाय निबन्धायासुरीमता मास्तु ते सम्पदं दैवीम् अभिजातोऽसि पाण्डव सद्भावे साधुभावे च सति एतत् प्रयुज्यते प्रशस्ते कर्मणि तथा शब्दः पार्थयुज्यते संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुः उपनिषत्सु